नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने क्ता प्रत्ययांतों के बारे में जानकारी प्राप्त किया। इस पाठ में उसी विषय का अनुवर्तन करेंगे। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे क्तप्रत्ययान्त रूपाणि ज्ञातवन्तः, तेषां प्रयोगमपि कर्तुं ज्ञातवन्तः। यथा छात्रैः विद्यालयः प्रविष्टः, शिक्षकैः कक्ष्या स्वीकृता, अस्माभिः गीतानि गीतानि, तेन श्लोकः रचितः। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? अस्तु, वदामः। भवती वदतु। मया नूतनवस्त्रं धृतम्। समीचीनं। भवान् वदतु। मया मृत्तिका आनीता। समीचीनं। भवती वदतु। कपिना फलं खादितम्। साधुना उपकारः कृतः। समीचीनं। लतया लेखनी दत्ता। उत्तमं। भवती वदतु। मया पाठः श्रुतः। भवती वदतु। मया फलम् आनीतम्। भवान् वदतु। सिंहेन हरिणः मारितः। उत्तमं। व्याघ्रेण मांसं खादितम्। समीचीनं। मया लेखनी स्वीकृता। पित्रा वस्त्रफेनकं क्रीतम्। समीचीनं। भवन्तः तप्रत्ययान्त रूपाणि उपयुज्य वाक्यानि अपि कर्तुं समर्थाः जाताः। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। सामान्यतः भूतकालार्थं सूचयितुं वयं क्तवत् प्रत्ययान्त रूपस्य उपयोगं कृत्वा वाक्यानि वदामः। एवमेव तस्मिन्नेव अर्थे क्तप्रत्ययान्त रूपस्य उपयोगमपि कदाचित् कुर्मः। अतः इदानीं शिक्षकः क्तवतु प्रत्ययान्तं वाक्यं वदति। भवन्तः क्तप्रत्ययान्त रूपेण परिवर्त्य तानि वाक्यानि वदन्ति। यथा शिक्षकः विद्यालयं प्रविष्टवान्, शिक्षकेन विद्यालयः प्रविष्टः, शिक्षकाः प्रकोष्ठान् प्रविष्टवन्तः, शिक्षकैः प्रकोष्ठाः प्रविष्टाः। एवं रीत्या भवद्भिः परिवर्त्य वाक्यानि वक्तव्यानि। परिवर्तनसमये शब्दस्य कर्मपदस्य लिङ्गविषये अवधानम् अत्यन्तम् आवश्यकम्। इदानीम् अहं वाक्यानि वदामि, परिवर्त्य वदन्तु। छात्रः प्रश्नं पृष्टवान्। छात्रेण प्रश्नः पृष्टः। अध्यापकः शिष्यं सूचितवान्। अध्यापकेन शिष्यः सूचितः। बालः हस्तं प्रक्षालितवान्। बालेन हस्तः प्रक्षालितः। शिष्यः गुरुं पूजितवान्। शिष्येन गुरुः पूजितः। अर्चकः देवम् आराधितवान्। अर्चकेन देवः आराधितः। सा मालां धृतवती। तया माला धृता। सीता रोटिकां खादितवती। सीतया रोटिका खादिता। बालिका सखीं निन्दितवती। बालिकया सखी निन्दिता। सः विद्यार्थिनीं बोधितवान्। तेन विद्यार्थिनी बोधिता। पितामही लेखनीं रक्षितवती। पितामह्या लेखनी रक्षिता। कपिः घटीं नीतवान्। कपिना घटी नीता।
गौरी पुस्तकं परिशीलितवती गौर्या पुस्तकं परिशीलितम् सेवकः जलम् आनीतवान् सेवकेन जलम् आनीतम् चित्रकारः चित्रं रचितवान् चित्रकारेण चित्रं रचितम् मुनिः अरण्यं गतवान् मुनिना अरण्यं गतम् अहं कार्यं सम्पादितवान् मया कार्यं सम्पादितम् समीचीनम् एतेषु सर्वेषु वाक्येषु कर्मपदम् एकवचनान्तम् आसीत् इदानीं कर्मपदं बहुवचनान्तं भवति तादृशानि वाक्यानि वदामि यथा कपयः वृक्षान् आरूढवन्तः कपिभिः वृक्षाः आरूढाः ते मधुराणि भक्षितवन्तः तैः मधुराणि भक्षितानि आरक्षकः चोरान् गृहीतवान् आरक्षकेण चोराः गृहीताः इत्येवं क्रमेण भवन्तः वाक्यानि वदन्ति वा अस्तु वदामः आरम्भे तव तु प्रत्ययान्तं वाक्यम् एकः वदति तस्य परिवर्तनं कृत्वा अन्यः तप्रत्ययान्तरूपेण वदति भवती वदतु श्रीमान् पाठान् पाठितवान् श्रीमता पाठाः पाठिताः भगिनी ग्रन्थान् उद्घाटितवती भगिन्या ग्रन्थाः उद्घाटिताः समीचीनं भवान् वदतु मालाकारः पुष्पाणि नीतवान् मालाकारेण पुष्पाणि नीतानि भवान् वदतु कुम्भकारः घटान् निर्मितवान् कुम्भकारेण घटाः निर्मिताः समीचीनं भवती वदतु गायिका गीतानि गीतवती गायिकया गीतानि गीतानि समीचीनम् इदानीम् एतस्यैव अभ्यासम् अन्यरीत्या कुर्मः अहं वाक्यानि तव तु प्रत्ययान्तरूपेण वदामि भवन्तः परिवर्त्य तप्रत्ययान्तरूपेण सामूहिकरीत्या वदन्तु भगिनी पुस्तकानि आनीतवती भगिन्या पुस्तकानि आनीतानि अधिकारी सेवकान् उक्तवान् अधिकारिणा सेवकाः उक्ताः सेविका अवकरान् क्षिप्तवती सेविकया अवकराः क्षिप्ताः सः बालकान् ताडितवान् तेन बालकाः ताडिताः पर्यवेक्षकः विद्यालयान् गतवान् पर्यवेक्षकेन विद्यालयाः गताः शिल्पी शिलाखण्डान् स्पृष्टवान् शिल्पिना शिलाखण्डाः सृष्टाः सः विषयान् अवगतवान् तेन विषयाः अवगताः शिक्षिका बालिकाः आहूतवती शिक्षिकया बालिकाः आहूताः सः महिलाः पृष्टवान् तेन महिलाः सृष्टाः अर्चकः देवताः पूजितवान् अर्चकेन देवताः पूजिताः सः महिलाः पृष्टवान् तेन महिलाः पृष्टाः वयं चित्राणि दृष्टवन्तः अस्माभिः चित्राणि दृष्टानि मूढाः पापानि कृतवन्तः मूढैः पापानि कृतानि कन्याः पुष्पाणि चितवत्यः कन्याभिः पुष्पाणि चितानि वध्वः आभूषणानि धृतवत्यः वधूभिः आभूषणानि धृतानि वञ्चकः वस्त्राणि चोरितवान् वञ्चकेन वस्त्राणि चोरितानि भवन्तः तव तु प्रत्ययान्तस्य स्थाने तप्रत्ययान्तरूपाणि उपयुज्य वाक्यानि कर्तुं समर्थाः जाताः तव तु प्रत्यांत रूपों के स्थान में
तप प्रत्यांत का उपयोग करके प्रयोग परिवर्तन कैसे करना है यह हमने जान लिया। इदानीम् अन्यम् एकं नूतनं विषयं स्पृशामः। भवन्तः जानन्ति एव भावे प्रयोगः इति अस्ति। यथा बालकः पतितवान्, शिष्यः धावितवान्। एतयोः वाक्ययोः कर्मपदं किम् इति पृष्टे उत्तरं नास्ति। यतोहि तस्मिन् वाक्ये कर्मपदं नास्ति। शिष्यः धावितवान् कर्मपदम् अस्ति वा? नास्ति। बालकः पतितवान् कर्मपदम् अस्ति वा? नास्ति। एतस्य वयं तप्रत्ययन्तरूपेण परिवर्त्य यदा वदामः तदा रूपम् एवं भवति। बालकः पतितवान् बालकेन पतितम्। शिष्यः धावितवान् शिष्येण धावितम्। समीचीनम्। अत्र कर्मपदमेव नास्ति, तत्कारणतः भावे प्रयोगे अपि कर्मपदं नास्ति। बालकाः पतितवन्तः बालकैः पतितम्। शिष्याः धावितवन्तः शिष्यैः धावितम्। एवम् अत्र एषः विषयः अवश्यम् अवलोकनीयः अस्ति। भावे तप्रत्ययसमये सर्वदा क्रियापदम् एकवचनान्तमेव तिष्ठति। बालकैः धावितम् शिष्यैः धावितम् इत्येवं रूपेणैव वाक्यानि भवन्ति। भवन्तः एवं भावे तप्रत्ययविषयेपि सम्यक् ज्ञातवन्तः। इदानीं केषाञ्चित् वाक्यानां प्रयोगपरिवर्तनं कुर्मः। बालकः पतितवान् बालकेन पतितम्। शिशुः रुदितवान् शिशुना रुदितम्। सः हसितवान् तेन हसितम्। बालिकाः लज्जितवत्यः बालिकाभिः लज्जितम्। वयं नर्तितवन्तः अस्माभिः नर्तितम्। दीपाः ज्वलितवन्तः दीपैः ज्वलितम्। समीचीनं। भवन्तः कर्मणि तप्रत्ययमपि ज्ञातवन्तः, भावे तप्रत्ययमपि सम्यक् ज्ञातवन्तः। भावे तप प्रत्यय का उपयोग जब किया जाता है तब तप प्रत्यांत का एक वचन रूप का ही प्रयोग होता है। कर्तृवाचक शब्द बहुवचन होते हुए भी तप प्रत्यांत का एक वचन का ही प्रयोग होता है। प्रयोग परिवर्तन समये कर्तृपदस्य कर्मपदस्य क्रियापदस्य च परिवर्तनं भवति इति भवन्तः ज्ञातवन्तः। अन्येषां शब्दानां का गतिः इति पृष्टे तेषां कुत्रापि परिवर्तनं नास्ति। एकं वाक्यं विलिख्य दर्शयामि। बालकः समुद्रतीरे सायंकाले सूर्यं पश्यति। यदा प्रयोगपरिवर्तनं कुर्मः तदा वाक्यं कथं भवति इति विलिख्य दर्शयामि। बालकेन समुद्रतीरे सायंकाले सूर्यः दृश्यते। बालकः इत्यस्य कथं परिवर्तनं जातमस्ति? बालकेन
सूर्यम् इत्यस्य कथं परिवर्तनं जातमस्ति? सूर्यः पश्यति इत्यस्य परिवर्तनं कथं जातमस्ति? दृश्यते। समीचीनं। समुद्रतीरे इत्यस्य परिवर्तनं नास्ति। समुद्रतीरे समुद्रतीरे, सायंकाले सायंकाले। अतः प्रयोग परिवर्तन समये कर्तृपदस्य कर्मपदस्य क्रियापदस्य च परिवर्तनं भवति, अन्येषां शब्दानां परिवर्तनं नैव भवति, तथैव तिष्ठति। इदानीम् एतादृशानां वाक्यानाम् अभ्यासं कुर्मः। धनिकः दरिद्रेभ्यः धनं ददाति। धनिकेन दरिद्रेभ्यः धनं दीयते। सः आपणतः पुस्तकम् आनयति। तेन आपणतः पुस्तकम् आनीयते। गौरीशः बालकेन सह वार्तालापं करोति। गौरीशेन बालकेन सह वार्तालापः क्रियते। सा बालकेन सह वार्तालापं करोति। बालकेन सह वार्तालापः क्रियते। रविः मित्रस्य लेखनीं स्वीकरोति। रविना मित्रस्य लेखनी स्वीक्रियते। चोरः कुञ्चिकया तालम् उद्घाटयति। चोरेण कुञ्चिकया तालः उद्घाट्यते। एवमेव अव्ययं तु सर्वदा अव्ययरूपेण एव तिष्ठति। तस्यापि उदाहरणम् अहमेव वदामि। सः शीघ्रम् अत्र आगच्छति। तेन शीघ्रम् अत्र आगम्यते। बालिका इदानीं सम्यक् जानाति। बालिकया इदानीं सम्यक् ज्ञायते। एवमेव त्वाप्रत्ययान्तस्य अव्ययस्य एकम् उदाहरणं ददामि। बालकः विद्यालयं गत्वा पठति। बालकेन विद्यालयं गत्वा पठ्यते। एवमेव तुमुन् प्रत्ययान्तस्य एकं वाक्यं वदामि। सः ग्रन्थं पठितुं विद्यालयं गच्छति। तेन ग्रन्थं पठितुं विद्यालयः गम्यते। एवं प्रयोगपरिवर्तन संदर्भे के नियमाः सन्ति ते सर्वे भवद्भिः सम्यक् ज्ञाताः। प्रयोग परिवर्तन जब किया जाता है तब कर्तृपद का, कर्म पद का और क्रियापद का परिवर्तन होता है। इन 3 शब्दों के अलावा दूसरे शब्द जो होते हैं उनका परिवर्तन नहीं होता है। यही विषय अभी तक उदाहरण के साथ बोधित किया गया है। इदानीं वयम् एकं सुभाषितं शृणुमः। सिंह शिशुरपि निपतति मदमलिन कपोल भित्तिषु गजेषु। सिंह शिशुरपि निपतति मदमलिन कपोल भित्तिषु गजेषु। प्रकृतिरियं सत्त्ववतां न खलु वयस्तेजसो हेतुः। सिंह शिशुरपि निपतति मदमलिन कपोल भित्तिषु गजेषु। प्रकृतिरियं सत्त्ववतां न खलु वयस्तेजसो हेतुः। श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। प्रौढः सिंहः गजं हन्ति इत्यत्र विशेषः नास्ति। सिंहः शिशुः चेदपि मदमत्तस्य गजस्य कपोलभित्तिं भेत्तुम् आक्रमणं करोति इति विशेषः। एवं वयः
पराक्रमस्य ओजस्वितायाः तेजस्वितायाः कारणं न भवति। सत्ववतां स्वभावः एव एषः। सुभाषित का अर्थ सिंह शिशु होते हुए भी मदोन्मत्त हाथी का गंडस्थल भेदन करने का ही विचार करता है। इसका अर्थ यह है कि जो महान है उसके तेजस्विता में आयु कारण नहीं होता है। इदानीं वयम् एकां कथां शृणुमः। कस्मिंश्चित् ग्रामे कश्चन साधुः आसीत्। तं सर्वदा एकः मनुष्यः उपदेशं ददातु, पारलौकिकविषयं वदतु इति सर्वदा पीडयति स्म। गुरुः एतस्य सत्त्वं जानाति स्म, अतः बहुकालपर्यन्तम् उपदेशं न दत्तवान्। कदाचित् तं मनुष्यम् आहूय उक्तवान्, भोः श्वः पर्वदिनम् अस्ति, भवतः गृहे पायसं कुर्वन्त्येव, श्वः मम निमित्तं भवान् पायसम् आनीय ददाति वा इति। तदा शिष्यः सन्तोषेण अङ्गीकृतवान्। अनन्तरदिने शिष्यः पात्रेण पायसं सुगन्धयुक्तम् आनीय दत्तवान्। तदा गुरुः एकं पात्रं तस्य पुरतः स्थापितवान्। शिष्यः तत् पात्रं पश्यति, भोः स्वामिन्, अहं किम् एतत् सुगन्धयुक्तं पायसम् एतस्मिन् मलिने पात्रे स्थापयामि किम् इति पृष्टवान्। तदा एषः साधुः उक्तवान्, भोः शिष्या, यद्यपि भवान् बहुदिनतः उपदेशं करोतु, पारलौकिकविषयं वदतु इति मां प्रार्थयते स्म, पश्यतु अद्य भवतः मुखादेव मम उपदेशसारः आगतः अस्ति। भवान् पृच्छन् अस्ति, एतस्मिन् मलिने पात्रे सुगन्धयुक्तं पायसं स्थापयामि वा इति। पश्यतु, पायसं स्थापयितुं भवतः शुद्धं पात्रम् अपेक्षितम्। एवमेव यदा उत्तमः विचारः श्रोतव्यः तदा अस्माकं मनः अपि स्वच्छं भवेत्। अस्वच्छे पात्रे यथा शुद्धं पायसं न स्थाप्यते तथैव मलिने मनसि उत्तमः विचारः न उप्यते। अतः आरम्भे मनः शुद्धं करोतु। यथा भोजनात् पूर्वं तण्डुलेषु विद्यमानान् शिलाखण्डान् पार्श्वे क्षिपन्ति, अवकरान् शोधयन्ति, एवमेव उत्तमस्य विचारस्य श्रवणात् पूर्वं मनः स्वच्छं भवेत्। तदा एव उपदेशस्य फलितांशः लभ्यते। अतः वयं सर्वेपि शुद्धेन मनसा उत्तमान् विचारान् सङ्गृह्णीमः, तेन एव अस्माकं सिद्धिः भवति। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद। Thank you.